श्रीमन्नारायणीयं दशकं 21। मध्योद्भवे भुवैलावृतनाम्नि वर्षे गौरीप्रधानवनिता जनमात्रभाजे सर्वेण मन्त्रनुतिभिः समुपास्यमानं सङ्कर्षणात्मकमधीश्वरसंश्रये त्वां भद्राश्वनामकैलावृतपूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणूयमानं कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देवहयशीर्षतनुं भवन्तं ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदं नरहरिं भगवन् भवन्तं वर्षे प्रतीचिललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गं लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणं तस्या प्रियाय धृतकामतनुं भजे त्वां रम्ये ह्युदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणं भक्तैकवत्सलममर्सु सुहृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तं वर्षं हिरण्मयसमाह्वयमौत्तराहम् आसीनमद्रिधृतिकर्मटकामटाङ्गं संसेवते पितृगणप्रवरोऽयमायं तं त्वां भजामि भगवन् परचिन्मयात्मन् किं चोत्तरेषु कुरुषु प्रिययाधरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राघ्रगृष्टघनपृष्ठगरिष्ठवर्ष्म त्वं पाहि विघ्ननुतयज्ञवराकमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिरामपरमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णु श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्ष्ये नारायणो नरसखः परिपाहि भूमन् प्लाक्षेर्करूपमयि इन्दुरूपं द्वीपे भजन्ति कुशनामनिवग्निरूपं करौञ्चेम्बुरूपमथ वायुमयं च शाके त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वपि कल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धिनरकं मम सिन्धुशायिन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतकलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।